अथ तंत्रोक्तं रात्रि सूक्तम् अथ तंत्रोक्तं रात्रि सूक्तम् अथ तंत्रोक्तं रात्रि सूक्तम् विश्वेश्वरीं जगद्धात्रीं ओम विश्वेश्वरीं जगद्धात्रीं ओम विश्वेश्वरीं जगद्धात्रीं स्थिति संहारकारिणीं स्थिति संहारकारिणीं स्थिति संहारकारिणीं वां विश्वेश्वरीं जगद्धात्रीं स्थिति संहारकारिणीं ओम विश्वेश्वरीं जगद्धात्रीं स्थिति संहारकारिणीं ओम विश्वेश्वरीं जगद्धात्रीं स्थिति संहारकारिणीं निद्रां भगवतीं विष्णोः निद्रां भगवतीं विष्णोः निद्रां भगवतीं विष्णोः अतुलां तेजसः प्रभुः अतुलां तेजसः प्रभुः अतुलां तेजसः प्रभुः निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः निद्रां भगवतीं विष्णोरतुलां निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः निद्रां वां भगवतीं विश्वेश्वरीं जगद्धात्रीं स्थिति संहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः ओम विश्वेश्वरीं जगद्धात्रीं स्थिति संहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः ओम विश्वेश्वरीं जगद्धात्रीं स्थिति संहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः ब्रह्मोवाच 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 त्वं स्वाहा त्वं स्वधा त्वं हि त्वं स्वाहा त्वं स्वधा त्वं हि त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका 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 त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये सुधा त्वमक्षरे नित्ये सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता त्रिधा मात्रात्मिका स्थिता त्रिधा मात्रात्मिका स्थिता सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता त्वं स्वाहा त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या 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 यानुच्चार्या विशेषतः यानुच्चाद्या विशेषतः यानुच्चाद्या विशेषतः अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः अर्धमात्रा स्थिता नित्या यानुच्चाद्या विशेषतः अर्धमात्रा स्थिता नित्या यानुच्चाद्या विशेषतः त्वमेव संध्या सावित्री त्वमेव संध्या सावित्री त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वं देवी जननी परा
त्वं देवि जननी परा त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषदा त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा अर्धमात्रा स्थिता नित्या यानुच्चार्य विशेषतः त्वमेव यानुच्चार्या विशेषतः यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा त्वयैतद्धार्यते विश्वम् त्वयैतद्धार्यते विश्वम् त्वयैतद्धार्यते विश्वम् त्वयैतत्सृज्यते जगत् त्वयैतत्सृज्यते जगत् त्वयैतत्सृज्यते जगत् त्वयैतत्सृज्यते त्वयैतद्धार्यते जगत् विश्व त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतद्धार्यते विश्वम् त्वयैसृज्यते जगत् त्वयैसृज्यते जगत् करेक्ट त्वयैतत्सृज्यते जगत् त्वयैतत्सृज्यते जगत् त्वयैतत्सृज्यते जगत् त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते त्वयैतत्पाल्यते देवी त्वयैतद्धार्यते फर्स्ट वन त्वयैतत्पाल्यते देवी त्वयैतत्पाल्यते देवी त्वयैतत्पाल्यते देवी त्वमत्सन्ते च सर्वदा त्वमत्स्यन्ते च सर्वदा त्वमत्स्यन्ते च सर्वदा त्वयैतत्पाल्यते देवि त्वमत्स्यन्ते च सर्वदा त्वयैतत्पाल्यते देवि त्वमत्स्यन्ते च सर्वदा त्वयैतत्पाल्यते देवि त्वमत्स्यन्ते च सर्वदा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमत्सन्ते च सर्वदा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमत्स्यन्ते च सर्वदा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमत्स्यन्ते च सर्वदा निसृष्टौ सृष्टिरूपा त्वं विसृष्टौ सृष्टिरूपा त्वं विसृष्टौ सृष्टिरूपा त्वं వన్ ఎందుకు వస్తుందమ్మా నిసృష్టౌ సృష్టిరూపాత్వం विसृष्टौ सृष्टिरूपा त्वं विसृष्टौ सृष्टिरूपा त्वं స్థితిరూపా చ పాలనే स्थितिरूपा च पालने स्थितिरूपा च पालने నిసృష్టౌ సృష్టిరూపాత్వం స్థితిరూపా చ పాలనే विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने తథా సంహృతిరూపాంతే तथा संहृतिरूपान्ते तथा संहृतिरूपान्ते జగతోస్య జగన్మయే जगतोस्य जगन्मये जगतोस्य जगन्मये తథా సంహృతిరూపాంతే జగతోస్య జగన్మయే तथा संहृतिरूपान्ते जगतोस्य जगन्मये तथा संहृतिरूपान्ते जगतोस्य जगन्मये निसृष्टौ सृष्टिरूपात्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोस्य जगन्मये विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने
तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महाविद्या महामाया महाविद्या महामाया महामेधा महास्मृतिः महामेधा महास्मृतिः महामेधा महास्मृतिः महाविद्या महामाया महामेधा महास्मृतिः महाविद्या महामाया महामेधा महास्मृतिः महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महामोहा च भवति महामोहा च भवति महादेवी महासुरी महादेवी महासुरी महादेवी महासुरी महामोहा च भवति महादेवी महासुरी महामोहा च भवति महादेवी महासुरी महामोहा च भवति महादेवी महासुरी महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वञ्च सर्वस्य प्रकृतिस्त्वञ्च सर्वस्य प्रकृतिस्त्वञ्च सर्वस्य प्रकृतिस्त्वञ्च सर्वस्य प्रकृतिस्त्वञ्च सर्वस्य गुणत्रय विभाविनी गुणत्रयविभाविनी प्रकृतिस्त्वञ्च सर्वस्य गुणत्रय विभाविनी प्रकृतिस्त्वञ्च सर्वस्य गुणत्रयविभाविनी प्रकृतिस्त्वञ्च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर् कालरात्रिर्महारात्रिर् महारात्रिश्च दारुणा महारात्रिश्च दारुणा कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा कालरात्रिर्महारात्रिर्महारात्रिश्च दारुणा कालरात्रि महारात्रि मोहरात्रि is not like a maharatri मोहरात्रिश्च दारुणा प्रकृतिस्त्वञ्च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा प्रकृतिस्त्वञ्च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा प्रकृतिस्त्वञ्च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा again प्रकृतिस्त्वञ्च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्तमीश्वरी त्वं श्रीस्त्वमीश्वरी ह्रीस्त्वं बुद्धिर्बोधलक्षणा ह्रीस्त्वं बोधलक्षणा ह्रीस्त्वं बुद्धिर्बोधलक्षणा ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं लज्जा पुष्टिस्तथा तुष्टिस्त्वं लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च शान्तिः क्षान्तिरेव च
शान्तिः क्षान्तिरेव च लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च शान्तिः शान्तिः क्षान्तिरेव च शान्तिः क्षान्तिरेव च लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा गदिनी चक्रिणी तथा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी चापिनी बाण शंखिनी चापिनी बाण भुषुंडी परिघायुधा भुषुंडी परिघायुधा शंखिनी चापिनी बाण भुषुंडी परिघायुधा शंखिनी चापिनी बाण भुषुंडी परिघायुधा शंखिनी चापिनी बाण भुषुंडी परिघायुधा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी चापिनी बाण भुषुंडी परिघायुधा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी चापिनी बाण भुषुंडी परिघायुधा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी चापिनी बाण भुषुंडी परिघायुधा सौम्या सौम्यतराशेषा सौम्या सौम्यतराशेषा सौम्येभ्यस्त्वति सुंदरी सौम्येभ्यस्त्वति सुन्दरी सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुंदरी सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुन्दरी सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा परापराणां परमा त्वमेव परमेश्वरी त्वमेव परमेश्वरी परापराणां परमा त्वमेव परमेश्वरी परापराणां परमा त्वमेव परमेश्वरी परापराणां परमा त्वमेव परमेश्वरी सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुंदरी परापराणां परमा त्वमेव परमेश्वरी सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी सौम्या सौम्यतराशेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किंचित् क्वचिद्वस्तु यच्च किंचित् क्वचिद्वस्तु सदसत्त्वाखिलात्मिके सदसद्वाखिलात्मिके यच्च किंचित् क्वचिद्वस्तु सदसत्त्वाखिलात्मिके यच्च किंचित् क्वचिद्वस्तु सदसद्वाखिलात्मिके यच्च किंचित् क्वचिद्वस्तु
सदसद्वाखिलात्मिके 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 यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके चिद्वस्तु सदसद्वाखिलात्मिके यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः तस्य सर्वस्य या शक्तिः तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा सा त्वं किं स्तूयसे तदा सा त्वं किं स्तूयसे तदा तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा तस्य सर्वस्य या शक्तिः तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यच्च किञ्चित् क्वचिद्वस्तु सदसत्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा यया त्वया जगत्सृष्टा जगत्स्रष्टा जगत्स्रष्टा जगत्सृष्टा यया त्वया जगत्सृष्टा यया त्वया जगत्सृष्टा जगत्पात्यत्ययो जगत् जगत्पात्यत्तियो जगत् जगत्पात्यत्तियो जगत् यया त्वया जगत्स्रष्टा जगत्पात्यत्ययो जगत् यया त्वया जगत्सृष्टा जगत्पात्यत्तियो जगत् यया त्वया जगत्सृष्टा जगत्पात्यत्तियो जगत् सोऽपि निद्रावशन्नेतः सोऽपि निद्रावशन्नीतः सोऽपि निद्रावशन्नीतः कस्त्वां स्तोतुमिहेश्वरः कस्त्वां स्तोतुमिहेश्वरः कस्त्वां स्तोतुमिहेश्वरः सोऽपि निद्रावशन्नेतः कस्त्वां स्तोतुमिहेश्वरः सोऽपि निद्रावशन्नीतः कस्त्वां स्तोतुमिहेश्वरः सोऽपि निद्रावशन्नीतः कस्त्वां स्तोतुमिहेश्वरः यया त्वया जगत्स्रष्टा जगत्पात्यत्ययो जगत् सोऽपि निद्रावशन्नेतः कस्त्वां स्तोतुमिहेश्वरः यया त्वया जगत्सृष्टा यया त्वया जगत्सृष्टा जगत्पात्यत्तियो जगत् सोऽपि निद्रावशन्नीतः कस्त्वां स्तोतुमिहेश्वरः यया त्वया जगत्सृष्टा जगत्पात्यत्तियो जगत् सोऽपि निद्रावशन्नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुशरीरग्रहण विष्णुशरीरग्रहण महमीशान एव च महमीशान एव च महमीशान एव च विष्णुशरीरग्रहण महमीशान एव च विष्णुशरीरग्रहणमहमीशान एव च विष्णुशरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वां कारितास्ते यतोतस्त्वां कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् कस्तोतुं शक्तिमान् भवेत् कस्तोतुं कस्तोतुं शक्तिमान् भवेत् कस्तोतुं शक्तिमान् भवेत् कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत्
कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत् विष्णुशरीरग्रहणमहमीशान एव च कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत् विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत् विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत् सात्वमित्थं प्रभावैः स्वैः सात्वमित्थं प्रभावैः स्वैः सात्वमित्थं प्रभावैः स्वैः उदारैर्देवि संस्तुता उदारैर्देवि संस्तुता उदारैर्देवि संस्तुता सात्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता सात्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता सात्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतो दुराधर्षा मोहयैतौ दुराधर्षा मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ वसुरौ मधुकैटभौ वसुरौ मधुकैटभौ मोहयैतो दुराधर्षा वसुरौ मधुकैटभौ मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ सात्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतो दुराधर्षा वसुरौ मधुकैटभौ सात्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ सात्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी प्रबोधं च जगत्स्वामी प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु नियतामच्युता लघु नियतामच्युता लघु మచ్యుతా కాదు మచ్యుతో ఇక్కడ తా ఉంది గురుగారు ఓకే ఓకే పుట్ ఇట్ తో ప్రబోధం చ జగత్స్వామి నియతామచ్యుతో లఘు नियतामच्युतो सारी प्रबोधं च जगत्स्वामी नियतामच्युतो लघु నియతామచ్యుతో లఘు ప్రబోధం చ జగత్స్వామి నియతామచ్యుతో లఘు प्रबोधं च जगत्स्वामी नियतामच्युतो लघु प्रबोधं च जगत्स्वामी नियतामच्युतो लघु బోధస్య క్రియతామస్య बोधश्च क्रियतामस्य హంతుమేతౌ మహాసురౌ हन्तुमेतौ महासुरौ బోధశ్చ క్రియతామస్య హంతుమేతౌ మహాసురౌ बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ప్రబోధం చ జగత్స్వామి నిజ్జతామచ్యుతో లఘు బోధశ్చ క్రియతామస్య హంతుమేతౌ మహాసురౌ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु
बोधश्चक्रियतामस्य हन्तुमेतौ महासुरौ प्रबोधञ्चक्रज प्रबोधञ्च जगत्स्वामी नियतामच्युतो लघु बोधश्चक्रियतामस्य हन्तुमेतौ महासुरौ। ఓం అథ తంత్రోక్తం రాత్రి సూక్తం వాం విశ్వేశ్వరీం జగద్ధాత్రీం స్థితి సంహారకారిణీం నిద్రాం భగవతీం విష్ణోరతులాం తేజసః ప్రభుః బ్రహ్మోవాచ త్వం స్వాహా త్వం స్వధా త్వం హి వషట్కారస్వరాత్మికా సుధాత్వమక్షరే నిత్యే త్రిధా మాత్రాత్మికా స్థితా అర్ధమాత్రా స్థితా నిత్యాయానుచ్చార్యా విశేషతః త్వమేవ సంధ్యా సావిత్రీ త్వం దేవి జననీ పరా త్వయేతద్ధార్యతే విశ్వం త్వయేతత్సృజ్యతే జగత్ త్వయేతత్పాల్యతే దేవి త్వమస్యంతే చ సర్వదా నిసృష్టౌ సృష్టిరూపా త్వం స్థితిరూపా చ పాలనే తథా సంహృతిరూపాంతే జగతోస్య జగన్మయే మహావిద్యా మహామాయా మహామేధా మహాస్మృతిః మహామోహా చ భవతి మహాదేవీ మహాసురే ప్రకృతిస్త్వం చ సర్వస్య గుణత్రయ విభావినీ కాళరాత్రిర్మహారాత్రిర్మోహరాత్రిశ్చ దారుణా త్వం శ్రీస్త్వమీశ్వరీ త్వం హ్రీస్త్వం బుద్ధిర్బోధలక్షణా లజ్జా పుష్టిస్తధాతుష్టిస్త్వం శాంతిః క్షాంతిరేవ చ ఖడ్గినీ శూలినీ ఘోరా గదినీ చక్రిణీ తథా శంఖినీ చాపిణీ బాణభుషుండీ పరిఖాయుధా సౌమ్యా సౌమ్యతరాశేష సౌమ్యేభ్యస్త్వతి సుందరీ పరాపరాణాం పరమాత్వమేవ పరమేశ్వరీ యచ్చ కించిత్ క్వచిద్వస్తు సదసత్వాఖిలాత్మికే తస్య సర్వస్య యా శక్తిః సా త్వం కిం స్తూయసే తదా యా త్వయా జగత్స్రష్టా జగత్పాత్యత్యయో జగత్ సోపి నిద్రావశన్నేతః కస్త్వాం స్తోతుమిహేశ్వరः విష్ణుశరీరగ్రహణమహమీశాన ఏవ చ కారితాస్తే యతో తస్త్వాం కస్తోతుం శక్తిమాన్ భవేత్ సాత్వమిత్థం ప్రభావైస్వైరుదారైర్దేవి సంస్తుతా మోహయుతో దురాధర్షా వసురౌ మధుకైటభౌ ప్రబోధంచ జగత్స్వామీ నీయతామచ్యుతో లఘు బోధశ్చక్రియతామస్య హంతుమేతౌ మహాసురౌ. ఓం సర్వం శ్రీ దుర్గామాతృచరణారవిందార్పణమస్తు. వాం అపరాధ సహస్రాణి క్రియంతే హన్నిశం మయా దాసోయమిమాం మత్వా క్షమస్వ పరమేశ్వరీ. ఆవాహనం న జానామి విసర్జనం పూజాం చైవ న జానామి క్షమ్యతాం పరమేశ్వరీ. మంత్రహీనం క్రియాహీనం భక్తిహీనం సురేశ్వరీ. యత్పూజితం మయా దేవి పరిపూర్ణం తదస్తు మే. అపరాధం కృత్వా జగదంబేతి చోచ్చరేత్ యాంగతిం సమవాప్నోతి నతాం బ్రహ్మాదయః సురాః. సాపరాధోస్మి శరణం ప్రాప్తస్త్వాం జగదంబికే. ఇదానీమనుకంప్యోహం యథేచ్ఛసి తథా కురు. అజ్ఞానాద్విస్మృతేర్భ్రాంత్యాయన్యోనమధికం కృతం. తత్సర్వం క్షమ్యతాం దేవి ప్రసీద పరమేశ్వరీ. కామేశ్వరి జగన్మాతః సచ్చిదానంద విగ్రహే. గృహాణార్చామి మాం ప్రీత్యా ప్రసీద పరమేశ్వరీ. గుహ్యాతిగుహ్య గోప్త్రీ త్వం గృహాణాస్మత్కృతం జపం. సిద్ధిర్భవతు మే దేవి త్వత్ప్రసాదాత్ సురేశ్వరీ. ఓం పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే
పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఓం సహనా భవత్తు సహనౌ భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. ఓం శ్రీ గురుభ్యో నమః. సర్వం శ్రీ దుర్గామాతృచరణారవిందార్పణమస్తు. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. ఓం